शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत् गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। ओम सरल संस्कृत गीता श्रवणाय सर्वेषां स्वागतम्। इदानीं वयम् अष्टादशाध्यायं पठामः। अष्टादशाध्याये द्विषष्टितमश्लोकः अस्माभिः पठितः। तमेव शरणं गच्छ सर्वभावेन भारत तत्प्रसादात् परां शान्तिं स्थानं प्राप्स्यसि शाश्वतम् इति श्लोकः। अत्र श्रीकृष्णः किं वदति, विषयः कः इत्युक्ते स्वभावजेन कौन्तेय मनुष्यः स्वभावजेन कर्मणा निबद्धः इति। स्वभावः इत्युक्ते किम्? स्वभावः इत्युक्ते सत्त्वगुणः रजोगुणः तमोगुणः इत्यादीनि अस्माकं इत्यादि खलु अस्माकं स्वभावः इत्युक्ते सत्त्वगुणस्य आधिक्यं वर्तते वा रजोगुणस्य आधिक्यं वर्तते वा इत्येव। स्वभावप्रभवैः गुणैः इत्यपि पूर्वमुक्तम्। स्वभावः प्रभवः उत्पत्तिस्थानं येषाम् अथवा उत्पत्तिस्थानम् इत्युक्ते कारणं स्वभावः अथवा स्वभावः कारणं येषां ते गुणाः अर्थात् सत्त्वरजस्तमो गुणाः इत्यपि पूर्वं दृष्टम्। अत्यन्तं मुख्यं वाक्यं तत् स्वभावप्रभवैः गुणैः इति। एवं एवम् अत्र यदि सर्वे जनाः स्वभावानुसारेण एव वर्तन्ते तर्हि शास्त्रस्य किं प्रयोजनम् इत्यपि प्रश्नः उदेति। शास्त्रस्यापि प्रश्नः उदेति खलु। परन्तु अत्र अस्माकं सनातनधर्मे अर्थात् अथवा वयं वेदान्तशास्त्रे सनातनधर्म इति पदं त्यजतु, वेदान्तशास्त्रमिति स्वीकुर्मः। वेदान्तशास्त्रे यावत्पर्यन्तं स्वभावः मनुष्यस्य जन्म उत्पादयति, मनुष्यस्य जन्मोत्पादने स्वभावस्य अथवा पूर्वकर्मणः प्राधान्यं वर्तते। तदनन्तरं यथेच्छया तदनन्तरं शास्त्राध्ययनात् स्वेच्छा वर्तते एव। एवं डिटर्मिनिसम् अण्ड् फ्री विल् इति आङ्ग्लभाषायां वदन्ति। किञ्चित् पर्यन्तं किं तत्र कर्मणः कार्यं वर्तते। कर्म इत्युक्ते अस्माकं कर्मफलं वर्तते खलु। कर्मफलस्य कार्यं किञ्चित् वर्तते एव। तदनन्तरं शास्त्राध्ययने अस्माकं स्वेच्छा अपि वर्तते। अतः शास्त्र अनर्थक्यम् इति प्रश्नः न उदेति अत्र। एवम् अत्र अनन्तरविषयः किम् ईश्वरः सर्वभूतानां हृद्देशे अर्जुन तिष्ठति भ्रामयन् सर्वभूतानि इत्यपि उक्तमासीत्। अत्रापि एकः प्रश्नः आसीत्, यदि ईश्वरः एव अस्मान् सर्वान् भ्रामयति, यन्त्रारूढानि यथा मायावी कश्चित् लोके कश्चित् मायावी भ्रामयति, एवमेव ईश्वरः अस्माकं बुद्धिगुहायां तिष्ठन् सर्वान् अस्मान् भ्रामयति इति यदा वदामः तदानीं कः प्रश्नः उदेति? तर्हि यद्यपि अहं पुण्यं कर्म वा करोमि अथवा पापं कर्म वा करोमि तस्य फलम् ईश्वरेण अनुभोक्तव्यमिति मम मनसि शङ्का भवति। यदि सर्वेषां कर्मणां स एव प्रेरकः स एव कर्ता तर्हि स एव अनुभोक्ता अपि इति प्रश्नः उदेति। एवं न चिन्तनीयं। यथा सूर्यस्य रश्मिः वर्तते, सूर्यकान्तिः वर्तते, सूर्यालोके एव वयं सर्वाणि कर्माणि कुर्मः। तर्हि तदानीं सूर्यस्य अपेक्षा नास्ति अस्माकं कर्मसु। अथवा आधुनिक उदाहरणं स्वीकर्तव्यं चेत् एलेक्ट्रिसिटी वर्तते। एलेक्ट्रिसिटी सर्वेषु यन्त्रेषु वर्तते। यन्त्रस्य स्वरूपानुसारेण एलेक्ट्रिसिटी प्रभावः भवति। यन्त्रस्य स्वभावानुसारेण एव एलेक्ट्रिसिटी कार्यं चालयति। एलेक्ट्रिसिटी स्वयमेव एवं त्वमेवं कुरु इति न वदति। एवमेव मनुष्याः अथवा जीवाः स्वकर्मणाम् अनुसारेण एव ते कर्माणि कुर्वन्ति। अनन्तरं च कर्माणि त्यक्तुं दुष्टकर्माणि त्यक्तुम् उत्तमकर्मसु प्रवेष्टुं च तेषां स्वेच्छा वर्तते इति अस्माभिः ज्ञातव्यम्। तत्र श्रीकृष्णः किमन्यद् अवदत्? तमेव शरणं गच्छ सर्वभावेन भारत इति शरणागति अपि उक्तवान्। इदानीं तदेव अनुसरति तत्र अनन्तरश्लोके अपि 63तमश्लोके 64तमश्लोके अपि तदेव पुनः शब्दान्तरैः वदति।
इदानीं 363तमः अस्माभिः द्रष्टव्यः। श्रीनिवास कृपया पठतु। तथैवाचार्य। इति ते ज्ञानमाख्यातं गुह्यात् गुह्यतरं मया विमृश्यैतदशेषेण यथेच्छसि तथा इति ते ज्ञानम् आख्यातं गुह्यात् गुह्यतरं मया विमृश्य एतद् अशेषेण यथेच्छसि यथा इच्छसि यथा इच्छसि तथा कुरु इति पदविभागः। अत्र किं श्रीकृष्णः किं वदति? शास्त्रं यद् वक्तव्यं तत् श्रीकृष्णेन उक्तं तदेव सः वदति। यद् यद् वक्तव्यमासीत् तत् सर्वमपि ते आख्यातम् इति। इदानीम् अर्जुनेन एव निश्चयः करणीयः, किं करणीयं किं न करणीयमिति अर्जुनेन निश्चयः करणीयः, तदेव श्रीकृष्णः वदति। इति ते इत्युक्ते तुभ्यं ज्ञानम् आख्यातं, ज्ञानम् आख्यातं। ज्ञानम् इति शब्देन अत्र अत्र व्याख्याकाराः किं लिखितवन्तः इत्युक्ते कर्मव्युत्पत्ति इति, सारी करणव्युत्पत्ति इत्युक्ते ज्ञायते अनेन इति ज्ञानमिति, ज्ञायते अनेन इति ज्ञानम्। एतावत्पर्यन्तं यत्किञ्चित् गीताशास्त्रम् उक्तं तेन आत्मतत्त्वं ज्ञायते इति, तेन ब्रह्मस्वरूपं ज्ञायते इति। एतावत्पर्यन्तं यद् गीता यदुक्तं किमुक्तं गीताशास्त्रमिति वदामः खलु, गीताशास्त्रम् एतावत्पर्यन्तम् उक्तं तेन किं ज्ञायते? आत्मतत्त्वं ज्ञायते, ब्रह्मणस्वरूपं ज्ञायते, ब्रह्मात्मैकत्वं ज्ञायते। आत्मा इत्युक्ते आत्मा ब्रह्मात्मनोः ऐक्यं तदपि ज्ञायते। एवम् अत्र ज्ञानं ज्ञायते अनेन इति ज्ञानं गीताशास्त्रमिति करणव्युत्पत्त्या इति आनन्दगिरिव्याख्यायां ते लिखन्ति। अनन्तरं च ज्ञानम् आख्यातम्, इत्युक्ते समन्तात् खलु, आख्यातम् इत्युक्ते समग्रम् उक्तं, न किञ्चिदपि अवशिष्टमस्ति तत्र, न किञ्चित् अवशिष्टमस्ति अस्ति। यद्यद् वक्तव्यं काम्यकर्माणि आरभ्य काम्यकर्माणि त्यक्तव्यानि इति, अनन्तरं च कथं निष्कामकर्मणि प्रवेष्टव्यमिति, अनन्तरं च कथं ध्यानयोगः करणीयः, कथम् आत्मसंयमयोगः करणीयः, अनन्तरं च कथं सगुण निर्गुण भक्ति इति मार्गद्वयं वर्तते इत्येवं सर्वमपि अस्माभिः दृष्टमस्ति। मध्ये कश्चित् इत्येवं सर्वमपि अस्माभिः दृष्टमस्ति। तत्सर्वमपि आख्यातम्, समग्रं ख्यातम्, आख्यातम् इत्युक्ते सम्पूर्णरीत्या उक्तमिति। अनन्तरं च गुह्यात् गुह्यतरं कीदृशं ज्ञानमेतत् इत्युक्ते गुह्यात् गुह्यतरं। गुह्यम् इत्युक्ते इदं तु ते गुह्यतमम् इति तत्र पूर्वं नवमाध्याये अपि वयं दृष्टवन्तः। गुह्यम् इत्युक्ते किम्? अत्यन्तं रक्षणीयं, गोपनीयं, श्रद्धया रक्षणीयमिति, श्रद्धया गुरुशिष्यपरम्परया एवं तत् शास्त्रं रक्षणीयमिति। कस्मात् कारणात् रक्षणीयं? गुह्यात् गुह्यतरं, गुह्यं गुह्यतरं गुह्यतमम् इति खलु, पासिटिव् कम्पेरिटिव् सूपर्लेटिव् इति। गुह्यं गुह्यं गुह्यतरं गुह्यतमम्। एवं गुह्यं गोप्यं, कस्मात् कारणात् गोप्यम् इत्युक्ते यदि क्षुल्लकाः अन्ये अन्ये जनाः सर्वे जनाः यदि शृण्वन्ति ते न विश्वसन्ति। यावत्पर्यन्तं चित्तशुद्धिः न भवति तावत्पर्यन्तं मनुष्यस्य विश्वासः न भवति अस्मिन् शास्त्रे। यत्किञ्चित् चित्तशुद्धिः भवति चेदेव अस्मिन् शास्त्रे विश्वासः भवति, विश्वासः जायते। तावत्पर्यन्तं विश्वासः न जायते एव। ब्रह्मात्मैकत्वज्ञानम् इत्युक्ते अहं ब्रह्मास्मि इति कृत्वा अहं किमपि कमपि हन्तुं शक्नोमि, किमपि मर्डर् कर्तुं शक्नोमि, किमपि दुष्कार्यं कर्तुं दुष्कर्म कर्तुं शक्नोमि इति मनुष्याः चिन्तयेयुः। अतः सामान्यजनाः, सामान्य इत्युक्ते पामर इत्युक्ते न वक्तुं शक्नुमः, अशुद्धान्तःकरणः, अशुद्धान्तःकरणः मनुष्यः यः भवति सः तस्मै न वक्तव्यम् इति अग्रे श्रीकृष्णः अपि वक्ष्यति। अतः गुह्यात् रक्षणीयम् एतत् सर्वं। शङ्कराचार्यः अपि ते व्याख्याकारः लिखन्ति मन्त्रतन्त्रस्वरूपात् गुह्यात् इति। मन्त्रतन्त्रस्वरूप, मन्त्रम् इत्युक्ते गुह्यं गोपनीयं, तन्त्रम् एवमेव रसायन रहस्यानि एवं तानि सर्वाण्यपि ते सर्वे अपि गोपनीयानि अथवा रक्षणीयानि भवन्ति। तेभ्यः सर्वेभ्यः अपि गुह्यतरम् इति, गुह्यात् गुह्यतरम्, अतिशयेन गोप्यं, गोप्यं रहस्यमति। कस्मात् कारणात् इत्युक्ते
आत्मैकत्व ब्रह्मात्मैकत्वं वदति। इदं शास्त्रमेव अहं ब्रह्मास्मि अथवा तत् त्वमसि इति जीव आत्म जीव ब्रह्मणोः ऐक्यं बोधयति। तस्मात् कारणात् इदम् अत्यन्तं गोपनीयं रक्षणीयं शास्त्रम्। सम्यक् ज्ञात्वा रक्षणीयम् इत्युक्ते सम्यक् ज्ञात्वा रक्षणीयमिति, पुस्तकेषु इति न, सम्यक् ज्ञात्वा रक्षणीयम्। कस्मात् कारणात् इत्युक्ते इदानीं सर्वदा सर्वेषु कालेषु वादाः भवन्ति खलु। पूर्वपक्षी कश्चिदागत्य किमपि वदति, तत्र अस्माकं शास्त्रे ब्रह्मणः स्वरूपं किम् इति वदति। ब्रह्म इत्युक्ते कश्चित् मनुष्यः, कश्चित् तत्र स्वर्गलोके निवसति, तत्र स्थित्वा अस्मान् सर्वान् पालयति इति इत्येतत् एव इति एतदेव एतावदेव तस्य चिन्तनं वर्तते चेत् तत् केवलं विश्वासः भवति, बिलीफ् इति भवति। परन्तु अस्माकं वेदान्तशास्त्रे बिलीफ् इति न, तत्र विचार्य सम्यक् विचार्य आत्मनः तत्त्वं किं, जीवः इत्युक्ते कः, परमात्मा इत्युक्ते कः, तयोः सम्बन्धः कः, जगत् नाम किम् इत्येतत् सर्वमपि सम्यक् शास्त्रीयरूपेण विचारितमस्ति। अतः गुह्यम् अत्यन्तं रक्षणीयम् इत्युक्ते अधीत्य रक्षणीयं, सम्यक् ज्ञात्वा रक्षणीयम् इति। रक्षणीयम् इत्युक्ते न एतत् सर्वमपि सीक्रेट् इति न, रक्षणीयम् इत्युक्ते सम्यक् ज्ञात्वा रक्षणीयमिति। गुह्यात् गुह्यतरं मया इति शब्दस्य अर्थः कः, शङ्कराचार्याः लिखन्ति सर्वज्ञेन ईश्वरेण इति। ईश्वरः स्वयमेव, ईश्वरः इत्युक्ते न तु पार्वत्याः भर्ता, ईश्वरः इत्युक्ते जगतः कारणम् इति। एवं जगन्नियामकः इति एवं सर्वदेवात्मकः इत्यपि इति सत्य सर्वमपि सर्वज्ञेन ईश्वरेण एवं मया सर्वज्ञेन ईश्वरेण उक्तं गुह्यात् गुह्यतरं सम्यक् आख्यातम्। अनन्तरं किम्, एतत् अशेषेण विमृश्य यथा इच्छसि तथा कुरु इति अर्जुनाय प्रबोधनम्। एतत् सर्वमपि सम्यक् विमर्श्य इति शब्दं वयं जानीमः। विमृश्य सम्यक् आलोच्य सम्यक् विचार्य, अर्थात् किं तत्र श्रीकृष्णः किम् उक्तवान्, काम्यकर्म आरभ्य मोक्षपर्यन्तं सर्वमपि उक्तवान्। यथा कालेज् मध्ये वा स्कूल् मध्ये वा 10th क्लास् आरभ्य 10th क्लास् तः आरभ्य 10th क्लास् तः PhD पर्यन्तं सर्वं ज्ञानम् अस्ति, तत्र एवमस्ति इति। परन्तु अस्माकम् अधिकारः कुत्र अस्ति इति अस्माभिरेव ज्ञातव्यम्। मम अधिकारः कुत्र अस्ति, 10th क्लास् प्रवेष्टव्यं वा, इंटर्मीडियेट् प्रवेष्टव्यं वा, BA ग्राजुयेशन् मध्ये प्रवेष्टव्यं वा। मम अधिकारः इत्युक्ते पवर् इति न, तेलुगु भाषायाम् अधिकारः इत्युक्ते पवर् इति वदामः, परन्तु अधिकारः इत्युक्ते संस्कृते एलिजिबिलिटी इति। मम अधिकारः कुत्र अस्ति इति अधिकारं ज्ञात्वा तत्र प्रवेष्टव्यं खलु। अतः विमृश्य एतत् अशेषेण समस्तमपि एतत् सर्वमपि तव मनसि किं वर्तते इति त्वमेव जानासि। अतः अस्माकं मनसि किमस्ति इति अस्माकमेव प्रत्यक्षं भवति खलु, न तु परेषां प्रत्यक्षं भवति। परप्रत्यक्षं न भवति, परन्तु स्वप्रत्यक्षमेव तत्सर्वं। मम मनसि किं वर्तते इति अहमेव जानामि। मम स्थितिः कीदृशी, मम कक्षा कुत्र अस्ति, मम अधिकारः कुत्र अस्ति इति अहमेव जानामि। अन्ये जनाः न जानन्ति। बहवः जनाः सर्वान् दृष्ट्वा वयं महाज्ञानी इत्यपि वदामः, परन्तु ज्ञानी यद्यपि उत्तमः ज्ञानी वर्तते चेदपि वयं न जानीमः सः ज्ञानी इति। सः साधारणमनुष्यरीत्या एव वसति। एवं स एव जानाति, तस्य वर्तनं दृष्ट्वा किमपि वयं ज्ञातुं शक्नुमः। अयं ज्ञानी, तस्य वर्तनं दृष्ट्वा किञ्चिदिव अनुमानं कर्तुं शक्नुमः। परन्तु वस्तुतः किं सः कीदृशः इति वयं वक्तुं न शक्नुमः। एवमेव स्वस्य अधिकारं स्वयमेव जानाति इति। अतः विमृश्य एतद् अशेषेण विमृश्य सम्यक् आलोच्य सम्यक् विचार्य विमर्शनं कृत्वा यथा इच्छसि त्वं तथा कुरु। यथा इच्छसि तथा कुरु इत्युक्ते ज्ञानयोगो वा कर्मयोगो वा, तत्र कुत्र तव स्थानं वर्तते, तव अधिकारः कुत्र वर्तते इति सम्यक् ज्ञात्वा सम्यक् आलोच्य त्वं कार्यं कुरु इति। श्रीकृष्णः बलात् त्वया एतत् करणीयम् इति न वदति।
यद्यद्वर्तते सम्पूर्णं बिग् पिक्चर् इति वदामः खलु सम्पूर्णम् आख्यातं सम्पूर्णरीत्या उक्तवान्। अनन्तरं च तव स्थानं कुत्र अस्ति इति त्वमेव ज्ञात्वा तदनुसारेण एव त्वं कार्यं कुरु इति आचार्येण उक्तं मया अङ्गीकर्तव्यम् इति न। श्रीकृष्णः वदति युध्यस्व युध्यस्व इति वदति मया युद्धोद्धव्यम् इति न। त्वमेव विचार्य मम मम किं मम सन्देशः एवमस्ति युद्धं कुरु इति सन्देशः वर्तते। परन्तु त्वमपि विमृश्य त्वमपि आलोच्य सम्यक् आलोच्य तव स्थानं ज्ञात्वा कार्यं कुरु आत्मावलोकनं कुरु इति। यदि चित्तशुद्ध्यर्थं कर्म करणीयं चेत् यदि यदि अर्जुनः चित्तशुद्धिं प्राप्तवान् चेत् तदानीं ज्ञानकक्षायां प्रवेष्टुं शक्नोति, तस्य अधिकारः वर्तते। चित्तशुद्धिं एतावत्पर्यन्तं न प्राप्तवान्, यद्यपि अर्जुनः विशुद्धान्तःकरणः इति उक्तं। विशुद्धान्तःकरणः इत्युक्ते ऋजुबुद्धिः इत्येव, परन्तु तस्य मनसि अपि कामक्रोधादयः सन्ति एव। एवं सोऽपि वैराग्यं न प्राप्तवान् एतावत्पर्यन्तं। यदा मनुष्यः वैराग्यं प्राप्नोति तदा एव अत्र ज्ञानमार्गे प्रवेष्टुं शक्नोति। एतावत्पर्यन्तं तद्दृष्ट्या अर्जुनस्य चित्तशुद्धिः नास्ति। अत एव तेन किं करणीयम् इत्युक्ते कर्मयोगः एव तेन कर्तव्यः इति अत्र विषयः। अनन्तरश्लोकं पठतु श्रीनिवास। सर्वगुह्यतमम्। देवाचार्य सर्वगुह्यतमं भूय शृणु मे परमं वचः इष्टोऽसि मे दृढमिति ततो वक्ष्यामि ते हितम्। सर्वगुह्यतमम् एक एव शब्दः। भूयः शृणु मे परमं वचः इष्टः असि मे दृढम् इति ततः वक्ष्यामि ते हितम्। सुलभः शब्दः। भूयः अहं वदिष्यामि, भूयः अहं वक्ष्यामि तन्मये परमं वचः, श्रेष्ठं वचः, श्रेष्ठवचनानि त्वं शृणु। कीदृशानि वचनानि इत्युक्ते सर्वगुह्यतमम्। पूर्वश्लोके गुह्यात् गुह्यतरम् इति उक्तम्। अस्मिन् श्लोके किमुक्तं? गुह्यतमम् इत्युक्तम्। को भेदः इति अत्र विषयः। गुह्यतरं गुह्यतमम् अत्र पूर्वश्लोकात् अत्र को विशेषः, कः विशेषः इति अत्र ज्ञातव्यः। सर्वेभ्यः सर्वगुह्यतम इत्युक्ते सर्वेभ्यः गुह्येभ्यः गुह्यतमम् इति। सर्वगुह्यतमम् इत्युक्ते सर्वेभ्यः गुह्येभ्यः गुह्यतमम् इति अत्र अर्थः। अर्थात् अत्यन्तं श्रद्धया सम्यक् अधीत्य सम्यक् श्रवणमननादीनि कृत्वा सम्यक् वैराग्यमपि प्राप्य सम्यक् रक्षितव्यम् इति। सर्वगुह्यतमं भूयः। भूयः भूयः इत्युक्ते पुनः इति। पुनः इत्युक्ते पुनः वक्ष्यामि इत्युक्ते अहं पूर्वमेव उक्तवान् इति। अग्रे वक्ष्यति श्रीकृष्णः मन्मना भव मद्भक्तो इति वदति खलु, तदेव अत्र भूयः वदिष्यामि। कस्मात् कारणात्? पूर्वमपि उक्तवान् मत्कर्म कृत् मत्परमः इति उक्तवान्। एवमेव मत्कर्म परमो भव इत्यादि वचनानि उक्तवान् खलु, तदेव अहं पुनः वक्ष्यामि इति अत्र विषयः। अस्मात् कारणात् एतावत्पर्यन्तं गुह्यं गुह्यं किं गुह्यतरं किं? गुह्यम् इत्युक्ते यत्र मधुसूदनसरस्वत्याः व्याख्या यदि वयं व्याख्यां पश्यामः चेत् गुह्यात् कर्मयोगात् इति ते लिखन्ति। गुह्यं नाम कर्मयोगः, कर्मयोगः अपि गुह्यमेव। गुह्यात् गुह्यतरं किं? ज्ञानयोगः इति। अनन्तरं च गुह्यतमं किम् इत्युक्ते ईश्वरशरणागतिः इति अत्र विषयः। ईश्वरशरणागत्या एव सुलभेन अत्यन्तम् उत्तमं प्रकृष्टं साधनं भक्तिः इति। भक्तिः इति अत्यन्तं प्रकृष्टं साधनं। कस्मात् कारणात् श्रीकृष्णेनापि उक्तं खलु, किं द्वादशाध्यायस्य आरम्भे एव श्रीकृष्णेन उक्तवान् खलु, तेषाम् अहं समुद्धर्ता इति उक्तवान्। तेषाम् अहं समुद्धर्ता इति। एवं भक्तियोगेन किं भवति इत्युक्ते ज्ञानमपि ज्ञानयोगस्य अनुष्ठानं करणीयम्। अर्थात् श्रवणमनननिधिध्यासनानि वैराग्याभ्यासः इत्यादीनि करणीयानि एव। युगपत् भक्तिः अपि करणीया इति। भक्त्या किं भवति इत्युक्ते मनः एकत्र स्थापितं भवति। भक्त्याः कारणेन मनः एकत्र स्थापितं भवति। अन्ये विषयाः अपगच्छन्ति, अन्ये विषयाः लोकविषयाः अपगच्छन्ति। अत एव भक्तिः इति अत्यन्तं प्रकृष्टं साधनम् इति। आत्मैकत्वज्ञाने
मोक्षसाधने च भक्तिः अत्यन्तं प्रकृष्टसाधनम् इति कृत्वा सर्वगुह्यतमं शरणागतिः इति अत्यन्तं प्रकृष्टं साधनम् इति। शृणु मे परमं वचः। गुह्यतमः इत्युक्ते अग्रिमश्लोके वक्ष्यति। अग्रिमश्लोके किं वक्ष्यति इत्युक्ते भक्तिः एव, भक्तिरेव मन्मना भव मद्भक्तः इत्येव वक्ष्यति। ईश्वरचरणत्वं वदति। शृणु मे परमं वचः। परमं वचः, परमम् इत्युक्ते परमं श्रेष्ठं प्रकृष्टमिति। प्रकृष्टं वचः मम वाक्यानि मम वचनानि इति। प्रकृष्टं वचः कस्मात् कारणात् पुनः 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 वदामि इत्युक्ते ऐ लैक् यू इति। कस्मात् कारणात् इत्युक्ते त्वं मम इष्टः प्रियः इति। इष्टोऽसि, इष्टोऽसि इत्युक्ते मम प्रियः, दृढं प्रियः निश्चयेन। तत्र कश्चित् सन्देशः न ले सन्देहस्य लेशः नास्ति इति। सन्देहलेशः अपि नास्ति इति। दृढम् इष्टः, त्वं दृढम् इष्टः, अत्यन्तम् इष्टः, निश्चयेन इष्टः इति कृत्वा इति कारणात् अहं ततो वक्ष्यामि। तथा इत्युक्ते अग्रिमश्लोकयोः अहं तव श्लोकाभ्याम् अहं वक्ष्यामि। ते हितम् एतत् सर्वं तव हितमेव, तव हितार्थमेव, अर्थात् परमं ज्ञानप्राप्तिसाधनम्। यदि पुनः अर्जुनः केवलं पापविषये एव तस्य विषये पापं प्राप्स्यामि इति पापविषये एव तस्य मनसि चिन्ता वर्तते चेत् त्वं ज्ञास्यसि। यदि युद्धं नाम स्वधर्मः। स्वधर्माचरणेन पापं प्राप्यते वा न वा इति अर्जुनः अपि सम्यक् ज्ञास्यति खलु। तदेव पापविषये शङ्का आसीत् खलु। तस्याः शङ्कायाः निवारणमपि ततो वक्ष्यामि ते सुखम् इति। साधनं दृढं चेत् कार्यसिद्धिः अवश्यं भवति। अत एव साधनं दृढं साधनं किम्? अत्र दृढं साधनमिति अत्र भक्ति एव दृढं साधनं, भक्तिरेव दृढं साधनम् इति अत्र विषयः। अत्र शङ्करानन्दस्य व्याख्या अपि द्रष्टव्या। शङ्करानन्दस्य व्याख्यायामपि गुह्यतमम् इत्यत्र ईश्वरैकशरणत्वेन कर्माचरणं गुह्यतमम् इति ते लिखन्ति। तत्र एतावत् केवलं तूष्णीं ज्ञानमार्गे स्थित्वा वैराग्यं प्राप्य गच्छति चेत् क्लेशो अधिकतरस्तेषाम् इति रीत्या। अनन्तरं च तद् युगपत् भक्तिः अपि वर्तते चेत् किम्? ईश्वरैकशरणत्वेन कर्माचरणं गुह्यतमम् इति। गुह्यतमं द्वयोर्मध्ये भेदः अत्र द्रष्टव्यः। अनन्तरश्लोकं पठतु श्रीनिवास। तथैव आचार्य। मन्मना भव मद्भक्तो मद्याजी मां नमस्कुरु। मामे वैष्यसि सत्यं ते प्रतिजाने प्रियोऽसि मे। पूर्वश्लोके श्रीकृष्णः किम् उक्तवान्? श्लोकयोः यथेच्छसि तथा कुरु इति न्यूट्रल् किञ्चित् डिस्टेन्स् मेंटेन् कृत्वा उक्तवान् आसीत्। कुत्र? 3षष्टितमश्लोके किञ्चिदिव दूरे दूरे स्थापयित्वा उक्तवान्। अनन्तरश्लोके 64तमश्लोके किम् उक्तवान्? त्वं मम प्रियः इति समय तत्र अङ्के स्वीकृतवान्। अङ्के स्वीकृत्य अरे त्वं मम पुत्रवत् पालनीयः इति वात्सल्येन श्रीकृष्णः वदति। मन्मनाः भव, मद्भक्तः भव, मद्याजी भव, मां नमस्कुरु, माम् एव एष्यसि सत्यं ते प्रतिजाने प्रियः असि मे। त्वं मे प्रियः असि। यु आर् डियर् टु मी। त्वं मे प्रियः असि। अत एव अहं किम् अहं वक्ष्यामि इदानीम्, अहं वदामि इदानीं पूर्वं दूरे स्थापयित्वा यथेच्छसि इति उक्तवान्। इदानीम् अङ्के आदाय वदति मन्मना भव। मन्मना इत्युक्ते मन्मना भव मद्भक्तो इति नवमाध्याये अपि वर्तते। नवमाध्याये अपि 34तमश्लोके 34 श्लोक 34 तत्र 34तमश्लोके मन्मना भव मद्भक्तो इति तत्रापि वर्तते। नवमाध्यायस्य अन्तिमश्लोकः तदेव स एव श्लोकः अत्रापि दृश्यते। मन्मना भव मद्भक्तः इति। मन्मनाः इत्युक्ते मयि इत्युक्ते अहं कः इत्युक्ते वासुदेवः। वासुदेवः इत्युक्ते वसन्ति जगन्ति अस्मिन् इति वासुदेवः इति स्वीकरणीयं, न तु वसुदेवस्य पुत्रः वासुदेवः।
अर्थात परमात्मा इत्येव स्वीकर्तव्यम्। मन्मना भव, सर्वदा मामेव मनसि स्थापयित्वा कर्माणि कुरु। सर्वदा भगवति चित्तं स्थापयित्वा अस्माभिः कर्माणि करणीयानि इति। मन्मना भव, मद्भक्तः। मद्भक्तः इत्युक्ते भगवद्भक्ति। मध्यमषट्के, गीतायाः मध्यमषट्के यदुक्तं तदेव अत्र मद्भक्तः इत्युक्ते मध्यमषट्के भक्तिमार्गः उक्तः खलु, तदेव मद्भक्तः। एवमेव मद्याजी, यजनं। यजनम् इत्युक्ते किं? कर्म। सर्वाणि कर्माण्यपि। यज्ञः इत्युक्ते न केवलं तत्र ऋत्विजः इत्यादि इत्यादि सर्वे जनाः भवन्ति तदेव स एव यज्ञः इति न। यज्ञशब्दस्य विस्तरेण अर्थः उक्तः खलु चतुर्थाध्याये। एवं द्रव्ययज्ञाः, तपोयज्ञाः, ज्ञानयज्ञाः इत्यादि सर्वाणि भवन्ति खलु। तत्र सर्वत्रापि अत्र यज्ञस्य निषेधः नास्ति। यज्ञस्य इत्युक्ते ऋत्विजः भवन्ति, कश्चित् ऋग्वेदपण्डितः, यजुर्वेदपण्डितः ते न भवन्ति इति न। कर्मापि वर्तते एव। कर्मसु अपि इति, कर्मसु अपि इति भगवदर्थक नीलकण्ठ लिखति, नीलकण्ठाचार्यः लिखन्ति भगवदर्थक कर्मकरणशीलः इति लिखन्ति। मद्याजी इत्युक्ते भगवदर्थक कर्मकरणशीलः। भगवदर्थमेव कर्माणि करोति, अत्र किमपि प्रयोजनम् उद्दिश्य इति न। एवं ईश्वरार्पणबुद्ध्या कर्म। कर्म अर्थात कर्म प्रधानम आद्यं षट्कमत्र। आद्यं षट्कमत्र अस्मिन् शब्दे मद्याजी इत्यत्र प्रथमषट्कं कर्मयोगः। मद्भक्तः इति द्वितीयषट्कं, तत्र ज्ञानयोगः न भक्तियोगः इति। मन्मना भव इत्युक्ते मनः तत्रैव स्थापयित्वा, अर्थात् ज्ञानयोगः इति। तत्र किञ्चिदिव नीलकण्ठाचार्याणां व्याख्यायां तत् द्रष्टुं शक्नुमः। मद्याजी मां नमस्कुरु। मां नमस्कुरु इति, माम् इत्युक्ते मां सर्वत्र नमस्कुरु इति। सर्वेषु भूतेषु मां दृष्ट्वा मां पश्य इति शङ्करानन्दव्याख्यायां वर्तते। तत्र अनेकाः सर्वाः व्याख्याः अस्माभिः किञ्चित् द्रष्टव्याः एव। यदि वयं व्याख्याः पश्यामः चेत् एकस्यां व्याख्यायाम् एकः विशेषः वर्तते, अन्यस्यां व्याख्यायाम् अन्यः विशेषः दृश्यते। एवं मां नमस्कुरु इत्युक्ते मामेव नमस्कुरु, अन्यान् देवान् मा नमस्करोतु इति न। यदा सामान्यतः किं वदन्ति, अन्य पाश्चात्यमतेषु किं पश्यामः, मामेव नमस्कुरु, यदि मां नमस्करोति चेत् तव शिरश्छेदः भविष्यति इति वदति। अथवा त्वं तत्र हेल् मध्ये भविष्यसि इति वदति खलु। देव एव वदति। परन्तु अस्माकं ग्रन्थे किं वदति, ये त्वन्यदेवता भक्ताः यजन्ते श्रद्धयान्विताः इति नवमाध्याये दृष्टमस्माभिः। ये तु अन्यदेवता भक्ताः भवन्ति तेऽपि मामेव हे कौन्तेय पूजयन्ति इति श्रीकृष्णेन उक्तं खलु। अतः माम् इत्युक्ते सर्वेषु भूतेषु ब्रह्मार्पणं, ब्रह्महविः, ब्रह्माग्नौ ब्रह्मणाहुतम् इति रीत्या सर्वत्र ब्रह्मदृष्टिं कुरु इति ते लिखन्ति के शङ्करानन्द व्याख्यायाम्। मां सर्वत्र नमस्कुरु इति। मां नमस्कुरु अथवा प्राकृतभक्त्या अपि। मां प्राकृतभक्त्या इत्युक्ते सर्व उपचारैः षोडशोपचारपूजा इत्यादीनि कुर्मः खलु, तत्र एवं रीत्या मां नमस्कुरु। माम् एव आगमिष्यसि, एष्यसि इत्युक्ते एष्यसि, मामेव एष्यसि एति इति खलु। आगमिष्यसि अर्थात् मम ऐक्यं प्राप्स्यसि इति, मदभेदं प्राप्स्यसि इति तत्र भाष्योत्कर्षदीपिकायां वर्तते। भाष्योत्कर्षदीपिका इति काचित् व्याख्या वर्तते खलु, धनपति महाशयेन लिखितं। तत्र मामेव एष्यसि, मामेव एष्यसि इत्युक्ते मदभेदज्ञानं प्राप्स्यसि, अहं ब्रह्मास्मि इति ज्ञानं प्राप्स्यसि इति तत्र व्याख्यातं। तदपि उत्तमा व्याख्याय, सा अपि उत्तमा व्याख्या एव। मामेव एष्यसि, सत्यं ते प्रतिजाने। प्रतिजाने, अहं प्रतिजाने इत्युक्ते अहं प्रतिज्ञां करोमि इति। प्रतिजानाति इत्युक्ते प्रतिज्ञां करोति, अहं प्रतिजाने इत्युक्ते अहं प्रतिज्ञां करोमि इति। सत्यं ते प्रतिज्ञां करोमि, मम प्रियः त्वं प्रियोऽसि मे इति। इत्येवं तत्र शङ्करभाष्ये एवं किं लिखन्ति, मयि इत्युक्ते वासुदेवे एव समर्पित साध्य साधन प्रयोजनः इति। साध्यं किं, साधनं किं, साध्यं साधनं प्रयोजनं सर्वमपि मयि एव समर्पितं। मयि मन्मना भव मद्भक्तः इत्युक्ते अहम् इति शब्दस्य अर्थः कः इत्युक्ते शङ्कराचार्याः लिखन्ति, मयि वासुदेवे एव समर्पित साध्य साधन प्रयोजनः।
अर्थात भगवद्भक्तिः अवश्यं मोक्षाख्यं फलं ददाति इति। भगवद्भक्तिः तेन सह अथवा तया सह किं श्रवणमननादीनि करणीयानि इति। केवलं भगवद्भक्तिः इत्युक्ते उत्तमलोकाः प्राप्यन्ते, परन्तु भगवद्भक्त्या सह श्रवणमननादीनि इत्यादीनि क्रियन्ते, अवश्यं तत्र मोक्षफलं प्राप्नोति मनुष्यः इति अत्र विषयः। अत्र शङ्करानन्दाः एवमपि लिखन्ति, अहं मद्भक्तः इत्यत्र सर्वदेवात्मकः नारायणः इति। अहं मद्भक्तः भव, अन्यान् देवान् मा पूजय इति न। मद्भक्तः इत्युक्ते अहम् इत्युक्ते कः, सर्वदेवात्मकः इति ते लिखन्ति। यत् उदाहरणमपि ददति, अग्नये स्वाहा इति वदामः। अग्नये स्वाहा इति यदा वदामः, तत्र अग्निः इति अन्या देवता इति न स्वीकरणीयम्, अन्या देवता इति न चिन्तनीयम्। अग्निः इत्युक्ते परब्रह्म इत्येव स्वीकरणीयम्। अग्निः इत्युक्ते परब्रह्म इति ज्ञात्वा मनसि निधाय अग्निकार्यं करणीयम् इत्यपि ते लिखन्ति। अग्निरपि ब्रह्मणः रूपमेव इति ज्ञात्वा इति। एवम् अत्र प्रतिजाने प्रियोऽसि मे इति। अत्र इदानीं अद्य शीघ्रमेव 3 श्लोकाः समाप्ताः इति मन्ये। तद् अलम् एतावत्पर्यन्तं अस्मिन् श्लोके किं वर्तते, मामेव ऐष्यसि सत्यन्ते प्रतिजाने प्रियोऽसि मे। पूर्वं गुह्यं कर्मयोगः उक्तः, गुह्यात् गुह्यतरं ज्ञानयोगः उक्तः। तदनन्तरं च अत्यन्तं प्रकृष्टं साधनं गुह्यात् गुह्यतमं सर्वगुह्यतमं किं, शरणागतिः इत्यपि लिखितमस्ति। न केवलं तूष्णीं शरणागतिः इति न, परन्तु ज्ञानमार्गे स्थित्वा शरणागतिः इति अस्माभिः तत्र ज्ञातव्यमस्ति। अत्र विरमामः। कश्चित् प्रश्नः वर्तते वा? धन्यवादः आचार्य। प्रश्नः नास्ति आचार्य। तर्हि अत्र विरमामः। हरिः ओं तत्सत्।